तनीया उपस्थिता सज्जनाः मम प्रणामः। अद्य अहं भवद्भ्यः नवरात्रिमहोत्सवस्य विषयं सम्यक् प्रस्तोतुमिच्छामि। नवरात्रि भारतवर्षे अतीव महत्त्वपूर्णः पर्वः अस्ति। अस्य पर्वस्य अर्थः नव आहानि यत्र भगवत्याः पूजनं क्रियते। अस्मिन् उत्सवे भगवती दुर्गा लक्ष्मी सरस्वती च त्रिविधा शक्तिरूपेण पूज्यन्ते। नवरात्रे प्रथम त्रिदिवसेषु मातुः दुर्गायाः पूजनं क्रियते। या शक्तिरूपा दानवनाशिनी च अस्ति। ततः परं त्रिदिवसेषु मातुः लक्ष्म्याः पूजनं भवति। या धर्म अर्थ ऐश्वर्य समृद्धिदायिनी अस्ति। अन्तिमेषु त्रिदिवसेषु मातुः सरस्वत्याः पूजनं क्रियते। या विद्या ज्ञानं च ददाति। दशमदिने विजयादशमी इति महोत्सवः आचर्यते, यस्य महत्त्वं विजयस्य धर्मस्य च प्रतीकः अस्ति। भारते नवरात्रे न केवलं धार्मिकभावना अपि च सांस्कृतिक आनन्दम् अपि दृश्यते। गुजरातप्रदेशे गरबारास, महाराष्ट्रे घटस्थापनं, बङ्गाले दुर्गापूजा इत्यादयः परम्पराः विशेषं शोभां वर्धयन्ति। अस्मिन् पर्वे एकः महान् सन्देशः अपि अस्ति। सत्यमेव जयते, असत्यं कदापि न। दुर्गादेवी असुरान् निहत्य धर्मस्य संरक्षणं कृतवती। अतः अस्मान् अपि द्रष्टव्यते परित्यागः कृत्वा सदाचारस्य सत्यस्य च पालनं करणीयम्। अतः वयं सर्वे नवरात्रे केवलं नृत्यगीतेन आनन्दं प्राप्नुयाम, किन्तु भगवत्याः चरणभक्तिश्रद्धा च स्थापयितुम् आवश्यकम्। इत्युक्त्वा भगवत्याः चरणकमलयोः प्रणम्य विरामामि। धन्यवादः।